येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं शास्त्रान्तिचणैर्पुण्यैर्महर्षिभिरहर्षितं विजयतित्तरा। वयं ह्यः अन्यादृक् अन्यादृशः एतावत्पर्यन्तं वयं दृष्टवन्तः। तत्र तदनन्तरं क्षोऽपि वाच्यः इति एकं वार्तिकमस्ति। क्षोऽपि वाच्यः इति तद् वस्तुतः ह्यः न अभवत् एतस्य। क्षोऽपि वाच्यः इति अस्ति। तत्र एवमस्ति, त्यदादिषु समान अन्ययोश्च दृशेः क्षोऽपि वाच्य इत्यर्थः इति वार्तिकस्य अर्थः। तत्र समान, तत्र त्यदादिगणे यदस्ति त्यदादिषु किमस्ति, समान अन्य, एतयोः द्वयोः समान अन्य, एतौ द्वौ एतयोः उपपदयोः दृशधातोः क्ष प्रत्ययः अपि भवति। क्षोऽपि वाच्यः इति अस्ति। क्षोऽपि वाच्यः, क्ष प्रत्ययः, क्ष इति प्रत्ययः, क्ष इति प्रत्ययः अपि भवति इति अर्थः। कदा कदा यदा समानशब्दः अन्यशब्दः एतदुपपदैः सति। दृशेः क्षः अपि वाच्यः, क्ष इति प्रत्ययः अत्र उच्यते इति तद् वार्तिकस्य अर्थः अत्र बालमनोरमायां तत्र दत्तमस्ति। तदाधारेण अत्र द्वित्राणि रूपाणि त्यदादि अनन्तरं त्यदादिगणस्यापि अस्ति, तदनन्तरं तत्र अन्य इति शब्दस्य अस्ति, समानशब्दस्य अस्ति। त्यदादिगणे तत्र त्यदादिषु इत्यपि अस्ति खलु, त्यदादिगणपठितशब्दानामपि भवति। अनन्तरं समानशब्दः, तदनन्तरं पुनः अन्यशब्दः, एतेषां प्रयोगे एवं भवति इति उक्तम्। अर्थात् क्ष इति प्रत्ययः भवति दृश्यधातोः, दृश्यधातोः क्ष प्रत्ययः भवति। दृश्यधातोः क्ष प्रत्ययः भवति तर्हि यदा तादृक्षः, सदृक्षः, अन्यादृक्षः इत्यादि रूपाणि सिद्ध्यन्ति। एकस्य रूपस्य प्रक्रियां पश्यामः। तदनन्तरम् अन्य सर्वं तदा समानं भवति। तत्र तच्छब्दः, तच्छब्दात् तत्र एवं भवति। तच्छब्दात् तादृशः, तादृक्षः इति अस्ति। एवं सदृक्षः, एवं असमानः, दृश्य समान अन्य इति वयं पूर्वं दृष्टवन्तः। तादृश इति शब्दः तादृक् इति भवति। तर्हि प्रसाद उठ पार्सल एकक्षणम् अहं किञ्चित् म्यूट् कुर्वन् अस्मि। अस्तु, तद् इति शब्दः, तद् इति शब्दात्
तद् प्लस तद् प्लस अम् तदनन्तरं किं भवति दृश धातु इदानीम् अनेन वार्तिकेन किं भवति क्षोपि वाच्यः इति वार्तिकेन क्षप् प्रत्ययः तद् अम्म दृश क्ष इति अलौकिकः विग्रहः। तर्हि तत्र किं भवति धातोः तत्र ककारस्य संज्ञालोपः भवति। तदनन्तरं किं भवति तत्र क्ष इति भवति। किं किं भवति इति वयं पश्यामः। शकारस्य शकारः भवति। तदा पुनः किं भवति एकं सूत्रमस्ति षठोः कः सि इति अस्ति। षठोः कः सि इति सूत्रेण तत्र पुनः दृशधातोः शकारस्य तत्र शकारः भवति। तदा वयं जानीमः व्रश्च भ्रश्च सृज मृज यज राज इति तत्र शकारस्य स्थाने शकारादेशः भवति। शकारादेशस्य स्थाने पुनः षडोः कः सि इति शकारः भवति। शकारस्य स्थाने ककारादेशः भवति। तत्र किं किं भवति इति पश्यामः एकक्षणं। केवलं धातुमात्रं स्वीकरोमि। दृश इति अस्ति। दृश इत्यस्य स्थाने दृश इति भवति। शकारस्य स्थाने शकारादेशः भवति। राइट। दृश स इति भवति। तदनन्तरं किं भवति तदनन्तरं तत्र ककारोत्तर सकारस्य आदेशप्रत्ययोः इति सूत्रेण किं भवति षकारः भवति। दृश षडो कस्य न प्रवर्तते वा? आदौ ककारः भवेत् सकारे परे। किमिति षठोः कः सि इति सत्यं। षठोः कः सि इति सूत्रेण किं भवति षकारस्य ककारः षकारस्य अत्र ककारः भवति। राइट। अभवत् न? मम एतत् कार्यं सम्यक् न करोति अर्थात् मम प्रिंट टाइपिंग। तदा इदानीं किम् अस्ति सकारः तत्र किम् अस्ति इदानीम् अग्रे आदेशप्रत्ययोः इति तत्र किं भवति इदानीं किं जातम् इदानीं पुनरेकवारं पश्यतु। दृश्य क्ष तदनन्तरं पुनः शकारस्य स्थाने शकारः तर्हि दृश इति अभवत्। तदनन्तरं पुनः तस्य किं भवति शकारस्य स्थाने षठोः कः सि इति सूत्रेण ककारः तर्हि तत्र ककारादेशः। ककारात् परं पुनः किं भवति सकारः भवति खलु। अत्र ककारः लुप्तः अस्ति। एकः ककारः लुप्तः अस्ति। इदानीम् एकक्षणम् अहं पश्यतु। एवमस्ति खलु दृक् सा पूर्वोक्तककारः तु लशक् वदति तस्य लोपः जातः। तद् द्वितीयवारं वस्तुतः लेखनस्य आवश्यकता नास्ति। तत्र लोपोत्तरमेव अत्रैव एवं भवति। दृक् सा इति भवति।
तदनन्तरं इदानीं एवं भवति। इदानीं सकारस्य शकारः भवति, सकारस्य शकारः भवति, तर्हि दृक्ष इति भवति, दृक्ष इति भवति न। तत्र किं जातम् इदानीं? इदानीं सकारादेशः, तत्रापि एतद् हलन्तं भवति, क्ष इति, तस्य अन्तिम अकारस्य उपदेशे अचनुनासिक इति तत्र लोपः अस्ति। तर्हि एकक्षणं किञ्चित् मम आतितः एवं भवति, एवं भवति। एवं भवति दृक्ष। इदानीं किमस्ति? ता इति तत्र दृक्ष इति जातं। तादृक्, क्षम्यताम्, कुत्रचित् दुष्टः जातः वा? सकारः पूर्ण एव वर्तते खलु? पूर्ण एव वर्तते, पूर्ण एव वर्तते। तादृक्षः इति शब्दः, रैट् रैट्, तादृक्षः, तादृक्षौ, तादृक्षः, रैट्। इदानीं त्यदादीनामः इति तद् अस्ति, तस्य त्यदादीनामः इति अत्वं भवति, तदनन्तरं तत्र ता ता इति भवति, रैट्। यदा त्यदादीनाम् आत्वं भवति, तदनन्तरं तादृक्षः इति रूपं भवति, रैट्। तत्र ता, किमर्थं कार्यं सम्यक् न करोति इति न जानामि। तादृक्ष, एवं भवति, तादृक्ष इति भवति। तस्मात् सुप्रत्ययः, तदनन्तरं तदा तादृक्षः इति रूपं भवति। तत्र द्वित्राणि सूत्राणि सन्ति, त्यदादीनामः इति अत्वम् इत्यादिकम् अस्ति। तद् अत्वा यदा पूर्ववत् तथा भवति। तत् पूर्वं यदा तत्र वयं कृतवन्तः न, तत्र किमस्ति, आसर्वनाम्नः इत्यादि सूत्राणि यथा पूर्वं करणीयं। तद्व्यः वयं दृष्टवन्तः। अन्यादृक्, अन्यादृशः इत्यत्र आसर्वनाम्नः इत्यादि सूत्राणि अस्माभिः करणीयम्। अस्तु, तर्हि एवं तादृक्षः इति रूपं भवति। सुप्रत्ययस्य ऋत्वे विसर्गे तादृक्षः इति भवति। तावदेव तत्र वक्तव्यम्। अन्य उदाहरणानि सदृक्षः, अन्यादृक्षः इति, तद् यथा पूर्वं यथा वयं कृतवन्तः तदेव करणीयं। केवलं प्रत्ययभागस्य भेदः भवति, अन्य सर्वं समानमेव भवति। तत्र सदृक् इत्यत्र एकं दृक् दृश्वदुषु इति सूत्रं स्मर्तव्यं। तत्र तेन सूत्रेण समान इत्यस्य स्थाने स इति आदेशः भवति। तद् वयं ह्यः दृष्टवन्तः, सदृक् सदृशः इत्यत्र। अन्यादृक्, अन्यादृक्षः, अन्यादृक्षः इत्यत्र आसर्वनाम्नः इति तत्र दीर्घः करणीयः। तदपि वयं ह्यः दृष्टवन्तः, यथा पूर्ववत् करणीयं। तावदेव अस्ति। तावदुक्त्वा वयम् अग्रिमसूत्रं प्रति गच्छामः। अग्रिमं सूत्रमस्ति, दीर्घं सूत्रमस्ति। सत्सु दिश द्रुह दुह युज विद भीत छित जि नि राजाम् उपसर्गे अपि क्विप् इति सूत्रम्। किं किम् अस्ति? सत्सु द्विषद्रुह दुह युज विद भिद छित जिनि राजाम् उपसर्गेऽपि क्विप् इति सूत्रमस्ति। तत्र सत् सूत्रं स्पष्टमस्ति। तत्र पश्यतु के शब्दाः भवन्ति इति। तत्र सत्, सु, द्विष, द्रुह, दुह, युज, विद, भिद, छित, जि, नि, राजाम्, एते शब्दाः तत्र सन्ति।
एतेषु उपपदेषु तत्र किं भवति? एभ्यः क्विप् स्यात् इति उक्तं। तत्र सुपि इति अनुवर्तते, कृत् इति अनुवर्तते। क्विप् इति प्रत्ययविधायकं सूत्रं, क्विप् इति प्रत्ययविधायकं सूत्रमस्ति। क्विप् प्रत्ययविधायकं सूत्रम्। तत्र किं किम् अस्ति? सत्, सु, द्विष, द्रुह, दुह, युज, विद, भित, छित, जि, नी, राज। तत्र किं भवति? एतेभ्यः एभ्यः क्विप् स्यात् इति उक्तम्। एभ्यः क्विप् स्यात् उपसर्गे सति असति च सुपि उपपते। तत्र नियमः एवमस्ति, उपसर्गे सति असति च, सत्यसति च सुपसर्गे इति। पश्यामः अत्र बहवः तत्र धातवः सन्ति, बहवः धातवः सन्ति। तेन कारणेन किञ्चित् दीर्घं विवरणमस्ति तस्य। सुपि इत्यनुवर्तते। तदनन्तरं किमस्ति? सदादिभ्यः धातुभ्यः, पश्यतु अत्र, सदादिभ्यः धातुभ्यः उपपदे उपसर्गेऽपि, उपपदे उपसर्गेऽपि कौमुद्यां किञ्चित् भिन्नमस्ति। कौमुद्यां तु वदति सुबन्धे उपपदे उपसर्गात् अथवा अनुपसर्गात् इति अस्ति। अत्रापि अस्ति उपसर्गे अनुपसर्गेऽपि, अर्थस्य विवरणे किञ्चित् भिन्नभेदः अस्ति। सदादिभ्यः धातुभ्यः सुबन्धे उपपदे उपसर्गेऽपि अनुपसर्गेऽपि क्विप् प्रत्ययः भवति इति तत्र सूत्रस्य अर्थः। किं किमस्ति अत्र? क्विप् प्रत्ययः भवति सदादिभ्यः धातुभ्यः सुबन्धे उपपदे उपसर्गेऽपि अनुपसर्गेऽपि उभयतापि भवति। उपसर्गेऽपि अनुपसर्गेऽपि क्विप् प्रत्ययः भवति इत्यर्थः। तत्र एतावत् मनोरमा एतद् पश्यामः, सिद्धान्तकौमुदीं पश्यामः। एभ्यः क्विप् स्यात् उपसर्गे सत्यति असति च सुपि उपपते इति उक्तं। तत्र अल्पं लघुविवरणमस्ति। एभ्यः क्विप् स्यात् उपसर्गे सति असति च सुपि उपपते इति अस्ति। सूत्रार्थः स्पष्टः। के धातवः? सत्, सु, द्विष, द्रुह, दुह, युज, विद, भिद, छित, जि, नी, अनन्तरं राज। एतेभ्यः धातुभ्यः इत्यर्थः क्विप् प्रत्ययः भवति। सुपि उपपते इति उक्तम्। उपसर्गे अनुपसर्गे च। सूत्रार्थः स्पष्टः। तत्र वयं पश्यामः, एकैकम् उदाहरणं पश्यामः। सूत्रार्थः स्पष्टः इति मन्ये। इतोपि विवरणस्य आवश्यकता नास्ति। अनुवृत्ति अस्ति, सुपि इति अनुवृत्ति। अन्य सर्वम् इदानीं नास्ति। पूर्वसूत्रपर्यन्तं याः अनुवृत्तयः आसन् तदत्र नास्ति। सुपि इति अस्ति, कृत् इति अस्ति। प्रत्ययः परश्च आद्युदात्तश्च धातोः इति एतत् पूर्णं तत्र अधिकारः। तत्र एवमस्ति, प्रथमम् उदाहरणमस्ति द्युसत् इति उदाहरणमस्ति। प्रथमम् उदाहरणं तत्र द्युसत् इति अस्ति। तत्र द्युसत् इत्यस्य प्रक्रियां वयं पश्यामः। तत्र कथमस्ति? तत्र धातु अस्ति षद्ल धातु। षद्ल धातु विशरण गति अवसादनेषु इति अस्ति। षद्ल धातु विशरण धातुमेव टैप् कुर्मः। षद्ल धातु एकक्षणं धातु अन्विष्य आनयितुं। षद्ल
धातोः अर्थः अस्ति किं विशरणगत्यवसादनेषु इति। धातु डायरेक्ट टाइप करोति चेत् न आयाति। विशरण एकक्षणं विशरण तालव्यः शकारः वर्तते तत्र। तद् अस्तु आगतम् तत्र एवमस्ति सद् धातु षद्ल षद्ल विशरणगत्यवसादनेषु इति अस्ति। षद्ल मूलधातु एवमस्ति। मूलधातुं दर्शयितुमेव एतद् आनीतवान्, अन्यथा सद् इति तु अस्ति। तत्र किमस्ति अनुबन्धलोपे अनन्तरं शकारस्य सकारे सद् इति भवति। विशरणगत्यवसादनेषु इति अस्ति धातु। एवं धातु अस्ति विशरणगत्यवसादनेषु इति धातु। तत्र किमस्ति सीदति सीततः इतः पूर्वम् आगतमिति मन्ये। एतत् धातु वयम् इतः पूर्वं दृष्टवन्तः एतं धातु कुत्रचित्। यदा वयं यदा अहम् इदानीं किञ्चित् स्मरामि तत्र एतत् सर्वम् उदाहरणं वयं दृष्टवन्तः यदा सीदन्ति मम कार्ताणि इत्यादि उदाहरणं भगवद्गीतायाः। एतत् सर्वं वयं तस्मिन् समये दृष्टवन्तः इति मन्ये। एनिवे ओके। तर्हि तत्र सद् इति धातु अस्ति। सद् मूलधातु अस्ति षद्ल अवसादनेषु। दिवि सीदति दिवि सीदति तत्र एतत् सर्वम् अस्ति खलु। विशरणमस्ति, गति अस्ति, अवसादनमस्ति इत्यादि अर्थाः सन्ति। तर्हि तत्र विग्रहवाक्यमस्ति द्युसत् इति उदाहरणं। द्युसत् तर्हि यः तत्र किं भवति दिवि सीदति स्वर्गे निवसति इत्यर्थे भी भवति। शरणं करोति, तत्र गच्छति, तत्र जीवति इत्यर्थे दिवि सीदति इत्यर्थे दिवि सीदति इत्यर्थे दिवि सीदति इत्यर्थे कथं भवति दिवि इति दिव दिवि सीदति इति अस्ति। तर्हि तत्र दिवि इति सप्तमी। तर्हि तत्र किं भवति दिव अनन्तरं पुनः किं भवति दिव इति प्रातिपदिकं। तस्मात् ङि प्रत्ययः सप्तमी एकवचनस्य ङि प्रत्ययः ङि प्रत्ययः तदनन्तरं सद् धातु सद् इति धातु। सद् धातोः अनेन सूत्रेण सत्सु द्विषद्रुह इत्यादि सूत्रेण तत्र क्विप् प्रत्ययः भवति। क्विप् प्रत्ययः भवति। क्विप् प्रत्ययः भवति। राइट। तर्हि दिव ङि सद् क्विप् इति भवति। तदनन्तरं पुनः किम् अवशिष्येत तत्र प्रत्ययः तु सर्वापहारी अस्ति। तत्र किमपि न अवशिष्येत। ककारस्य संज्ञालोपः, पकारस्य संज्ञालोपः, इकारस्य उपदेश अर्थलोपः, वकारस्य वेरपृक्तस्य इति लोपः। तेन कारणेन तत्र किं भवति तत्र सद् इति तु भवति। सद् अनन्तरं सर्वोपहारी इति अहं दर्शयितुं केवलम् एतत् स्थापितवान् अस्मि। तद् केवलम् अवगन्तुं प्रत्ययः लुप्तः पूर्णलुप्तः इति दर्शयितुम् अहं शून्यं स्थापितवान् अस्मि तत्र। तत्र पुनः किं भवति तत्र इदानीं वयम् एतेन सह योजयामः। इदानीं दिव ङि सद् इति भवति। दिव ङि सद् इति स्थिते तत्र समासः भवति। समासो भूत्वा सुप् प्रत्ययस्य लोपः भवति। तर्हि किं भवति दिव अनन्तरं सद् इति तिष्ठति। दिव अनन्तरं सद्। दिव इति वकारस्य तत्र किं भवति दिव उत् इति अलङ्कृतपुल्लिङ्गप्रकरण सूत्रमस्ति। दिव उत् इति एकं सूत्रं। दिव उत् इति सूत्रेण तस्य वकारस्य स्थाने किं भवति सम्प्रसार उकारः भवति। उकारः भवति। तर्हि दि इति भवति वकारस्य स्थाने उकारः भवति अनन्तरं सद् इति भवति। एवं भवति। इदानीं तत्र किं भवति
तत्र तस्य उकारस्य आदेशः भवति, उकारादेशः भवति दिव उत् इति सूत्रेण। अनन्तरम् इदानीम् इकार उकारयोः मध्ये इको यणचि इति सूत्रेण यणादेशः भवति। यणादेशः भवति चेत् तत्र द्यु इति भवति। द्यु अनन्तरं मिलित्वा द्यु अनन्तरं सद् इति भवति। मिलित्वा द्युसद् इति भवति। द्युसद् इति भवति। द्युसत् इति भवति। तदनन्तरं द्विसद् इति प्रातिपदिकं भवति। द्विसद् इति प्रातिपदिके सति तस्मात् किं भवति? द्युसद् अनन्तरं सुप्रत्ययः। द्विसद् सुप्रत्ययः। अल्ङ्याभ्यो दीर्घासुतिस्य पृक्तं हल् इति सूत्रेण तस्य लोपः। वावसाने इति सूत्रेण तस्य दकारस्य चर्त्वं, वैकल्पिकं चर्त्वं। तर्हि तत्र द्यु सत् इति प्रथम एकवचनं रूपं द्युसत् इति रूपं सिद्ध्यति। द्युसत् इति रूपं सिद्ध्यति। इति प्रथमम् उदाहरणं तस्य। प्रथमम् उदाहरणं तस्य अभवत् द्युसत् इति अस्ति। तर्हि तदनन्तरं पुनः द्वितीयम् उदाहरणम् अस्ति। तत्र किमस्ति? उपनिषत् इति उदाहरणमस्ति। उपनिषत् इति उदाहरणम्। उपनिषदपि एवमेव व्युत्पन्नः शब्दः। उपनिषद् इत्यत्र किं भवति? तत्र के उप इति उपसर्गः, नि इति उपसर्गः। यदा उपनिषीदति इत्यर्थः, उपनिषीदति, अन्यथा निश्चिनोति वेदानां गूढार्थान् इति उपनिषत् इति तस्य व्याख्या। तस्य कथमस्ति? उपनिषीदति अथवा निश्चिनोति। किं निश्चिनोति? किं निश्चिनोति? तत्र वेदानां गूढार्थान् निश्चिनोति इति उपनिषत्। तत्र वेदानां गूढार्थान् निश्चिनोति इति उपनिषत्। तत्र किं किम् अस्ति? उपसर्गद्वयं पूर्वम् उप नि समानमेव अस्ति। उप अनन्तरं नि इति उपसर्गपूर्वक सद्। तत्र उपसर्गपूर्वकम् अनुपसर्गमिति द्वयमपि अस्ति इति कृत्वा एतद् दर्शयति। अत्र पूर्वम् उक्तं खलु उपसर्गे अथवा नि। उप नि अनन्तरं सद् एवं भवति। अन्य सर्वं यथा पूर्वं भवति। उप नि सद् इति भवति। तर्हि पुनः किप् प्रत्ययः, किप् प्रत्यये सति अन्य सर्वं यथा पूर्वं तत्र सद् किप् भवति। तदनन्तरं तस्य पुनः सर्वलोपः भवति। उपनिषद् सकारस्य तत्र किं भवति? सकारस्य षत्वं भवति। सकारस्य षत्वं भवति। तत्र सादिरप्रतेः इति एकं सूत्रमस्ति। सादिरप्रतेः इति तेन सूत्रेण तत्र भवति। तत् सूत्रम् अस्माभिः पूर्वं न दृष्टम् इति मन्ये। सादिरप्रतेः इति सादि सदिरप्रत्ययः सदिरप्रतेः सादिने सदिरप्रतेः इति अस्ति सूत्रं। तत्र सदिः अप्रतेः इति अस्ति। सदिः अप्रतेः इति सदेः सकारस्य उपसर्गस्थान् निमित्तात् अप्रतेः उत्तरस्य मूर्धन्यादेशः भवति इति। यदा निषीदति, विषीदति, निषीदत् इत्यादि रूपाणि भवन्ति। तत्र निषीदति इत्यत्र पश्यतु। नि उपसर्गपूर्वक सीदति, तर्हि निषीदति इति भवति। वि उपसर्गपूर्वक सीदति, विषीदति, निषीदत्, विषेद इत्यादि रूपाणि भवन्ति। यदा निष तत्सर्वम् एतेन सूत्रेण भवति। तत्र सदेः सकारस्य उपसर्गस्तात् निमित्तात् प्रतेः उत्तरस्य अप्रतेः उत्तरस्य किं भवति? मूर्धन्यादेशः भवति इति अस्ति। तदनुसारम् अत्र किं भवति? इदानीं
उपनि इति अस्ति उपनि अनन्तरं सकारस्य स्थाने षकारः सकारादेशः मूर्धन्यादेशः श अनन्तरं द इति उपनिषद् इति भवति उपनि उपसर्गपूर्वक सद् धातु उपनिषत् इति अनन्तरं यथा पूर्वं तत्र किं भवति सकारस्य दकारस्य चर्त्वे उपनिषत् वावसाने इति उपनिषत् इत्यपि रूपमस्ति उपनिषद् इत्यपि रूपमस्ति इति रूपद्वयं तत्र भवति एवमेव अन्य उदाहरणानि अपि द्रष्टव्यानि तत्र यदा एवं भिन्न भिन्न उदाहरणानि शुचौ सीदति इति स्वीकुर्मः तर्हि शुचिष्यत् इति भवति अन्तरिक्षे सीदति इति स्वीकुर्मः अन्तरिक्षसत् इत्यादि उपसीदति उपसत् इत्यादि रूपाणि भवन्ति तस्य अग्रिमधातुः अस्ति तत्र सत् इत्यनन्तरं सु इति धातुः अस्ति सु इति अस्ति शूङ् प्राणिगर्भ विमोचने इति धातुः कः धातुः शूङ् धातुः अग्रिम उदाहरणं तत्र शूङ् एतदस्ति धातु शूङ् प्राणिगर्भ विमोचने इति धातु प्रयोगे तु सु इति दृश्यते प्रयोगे तु सु इति भवति मूलधातु अस्ति शूङ् धातु मूलधातु अस्ति अनन्तरं तत्र शूङ् धातु प्राणिगर्भ विमोचने इति अस्ति सूते सुवाते सुवते इति सिद्धरूपं भवति आत्मनेपदी सकर्मक धातु वेट् तत्र उदाहरणं तु अस्ति अण्डसू इति उदाहरणम् अण्डसूः इति उदाहरणम् अण्डसूः इति तत्र किमस्ति अण्डान् सूते इति इत्यर्थे अण्डसू इति सामान्यतः कुक्कुटी इत्यर्थः अण्डसूः इत्युक्ते कुक्कुटी इत्यर्थः भवति अन्यथा परमात्मा इत्यपि अर्थः अस्ति अण्डसु इति ब्रह्माण्डरूप ब्रह्माण्डं ददाति इति ब्रह्माण्डं क्रियेट् करोति इत्यर्थे किं भवति तत्र ब्रह्म इत्यर्थे परमात्मा इत्यर्थेपि अण्डसूः इति प्रयोगः अस्ति अण्डसूः इति तत्र एवमस्ति शूङ् इति धातु तदनन्तरं तत्र किम् अण्डसूः इति प्रक्रिया तु सरला अस्ति तत्र अण्डशब्दः किं किं भवति अण्डं ददाति इति वा अण्डं सूते इति वा तथा वयम् अण्डं सूते इति स्वीकुर्मः एकवचनं स्वीकुर्मः चेत् तत्र अंड इति शब्दः अम् इति भवति प्रक्रियायां मध्ये अनन्तरं सुधातुः किप् इति अलौकिक विग्रहः एवं भवति तत्र किमपि नास्ति सर्वापहारी भवति तेन कारणेन अंड अनन्तरं सु इति भवति अंडसु इति जातम् अंडसु इति स्थिते एतत् सर्वं यथा पूर्वम् अत्र ङस् प्रत्ययः भवति किप् प्रत्ययः भवति चेत् कर्तृकर्मणोः कृति इति एकवारं तद् पुनस्मारणार्थं वदामि ङस् प्रत्ययः भवति खलु भवन्तः जानन्ति तत् ङस् प्रत्ययः भवति ङस् अनन्तरं सु भवति पुनः किं भवति तत्र समासः समासोत्तरं सुपोधातु प्रातिपदिकयोः इति सलोपः एवं तस्मात् सुप्रत्यये अंडसु इति सुप्रत्ययस्य ऋते विसर्गे अंडसूः इति इति भवति तत्र अंडसूः अंडसुवौ अंडसुवः इति सिद्धरूपं भवति अंडसूः अंडसुवौ
अंडसुवः इति तत्र सिद्धरूपम् एवमस्ति। सुप्रत्ययस्य रुक्ते विसर्गे अंडसुः। प्रसूः इति अपरं रूपं। प्रसूः इति तत्र किमपि न, प्र इति उपसर्गपूर्वक सु धातोः प्रसूः इति। यदा अंडसूः इव प्रसूः प्रसु प्रसूः इति। प्रकर्षेण सूते, प्रकर्षेण सूते इति इत्यर्थे प्रसूः इति शब्दः। प्रकर्षेण सूते इति प्रसूः। तत्र अग्रिमम् उदाहरणं, तस्य प्रक्रिया इति किमपि नास्ति, तद् भवन्तः जानन्ति। अग्रिमं प्रसूः अनन्तरं मित्रद्विट् इति अस्ति। मित्रद्विट् यथा तत्र पुनः अग्रिमधातुता सत अभवत्, सु अभवत्, तदनन्तरम् इदानीं द्विष इत्यस्य द्विष धातु द्विष अप्रीतौ इति धातु अस्ति। द्विष अप्रीतौ, द्विष अप्रीतौ इति अस्ति। द्विष अप्रीतौ इति अदादिगणपठितधातुः। अदादिगणपठितधातुः अस्ति, उभयपदी अस्ति। द्वेष्टि इत्यपि रूपमस्ति, द्विष्टे इत्यपि रूपमस्ति। द्वेष्टि द्विष्टः द्विषन्ति इति अस्ति अदादिगणपठितधातुः। तत्र मित्रद्विट् इति अस्ति। मित्रद्विट् इति अस्ति। मित्रं द्वेष्टि इति लौकिकविग्रहः। मित्रं द्वेष्टि इति लौकिकविग्रहः। अलौकिकविग्रहं पश्यामः। मित्र अम्म अनन्तरं द्विष अनन्तरं किप् इति अलौकिकविग्रहः। एवम् अलौकिकविग्रहः भवति। किप् सर्वापहारी, अम् इत्यस्य स्थाने ङस् भवति, तस्य लोपः भवति। तदनन्तरम् अवशिष्येत मित्र अनन्तरं किं भवति, द्विष इति अवशिष्येत। मित्र एवं भवति। मित्र द्विष इति भवति। मित्रद्विष इति प्रातिपदिकं भवति। मित्रद्विष इति प्रातिपदिकं भवति। तस्मात् प्रातिपदिकात् पुनः सुप्रत्ययः भवति। मित्रद्विष सुप्रत्ययः भवति। सुप्रत्ययस्य लोपः भवति। अनन्तरं झलां जशोन्ते इति सूत्रेण तस्य जस्त्वं भवति। मित्र अनन्तरं द्वि अनन्तरं तत्र झलां जशोन्ते इति जस्त्वं भवति। तर्हि तत्र डकारः भवति। झलां जशोन्ते इति मित्रद्विड इति भवति। मित्रद्विड इति स्थिते तत्र वावसाने इति सूत्रेण चर्त्वं भवति। चर्त्वं भवति चेत् मित्रद्विट् इति एकं रूपं भवति। अनन्तरं मित्रद्विड इत्यपि एवं मित्रद्विट् मित्रद्विड इति रूपद्वयं। मित्रद्विट् मित्रद्विषौ मित्रद्विषः इति सिद्धरूपं भवति। मित्रद्विट् मित्रद्विषौ मित्रद्विषः इति तस्य सिद्धरूपं भवति। एवं प्रयोगः। प्रद्विट् इति समानमेव अस्ति। तत्र प्रकर्षेण द्वेष्टि, प्रकर्षेण द्वेष्टि, प्रकर्षेण द्वेष्टि इति प्रद्विट्। मित्रधृक् इति अस्ति। मित्रधृक् इति अस्ति। तत्र किमस्ति, द्रुह धातु। द्रुहहिंसायां द्रुह जिघांसायाम् इति धातु अस्ति। तत्र
कः धातुः अस्ति? द्रुह अस्ति खलु। किमर्थं द्रुह धातुः न भवति? द्रुह जिघांसायां द्रुह्यति इति अस्ति खलु। द्रुह न, ओ अच्छा, एतत् अस्ति द्रुह जिघांसायाम् इति अस्ति। द्रुह्यति, द्रुह्यतः, द्रुह्यन्ति इति द्रुह धातु। द्रुह्यति, द्रुह्यतः, द्रुह्यन्ति इति द्रुह जिघांसायां परस्मैपदी तत्र एवमस्ति। एवं धातु अस्ति जिघांसायाम् इति। तस्मात् मित्रधृक् इति शब्दः। मित्रं द्रुह्यति इति लौकिकविग्रहः। मित्रं द्रुह्यति, मित्रधृक् इति अस्ति खलु। मित्रं द्रुह्यति। अलौकिकविग्रहः मित्र अम अनन्तरं द्रुह धातु तस्मात् किप्पु प्रत्ययः। अनेन सूत्रेण किप्पु प्रत्ययः इति अलौकिकविग्रहः। एषः अलौकिकविग्रहः। राइट। मित्र अम द्रुह किप् इति अलौकिकविग्रहः। अत्रापि एवमेव भवति। अम् इत्यस्य तत्र ङस् प्रत्ययः भवति, तस्य लोपः भवति। तर्हि अग्रिम स्टेप् मध्ये साक्षात् प्रातिपदिकं भवति। मित्र इति अस्ति, अत्र किप् सर्वलोपी अस्ति। द्रु अनन्तरं ह। मित्रद्रुह इति अभवत्। मित्रद्रुह इति प्रातिपदिकं, तस्मात् सुप्रत्ययः। मित्रद्रुह इति प्रातिपदिकं, तस्मात् सुप्रत्ययः। तत्र कथं, तत्र वस्तुतः एतत् सर्वं हलन्तपुल्लिङ्गप्रकरणस्य विषयः। हलन्तपुल्लिङ्गप्रकरणस्य विषयः। तत्र वस्तुतः बहूनि सूत्राणि सन्ति। एतत् सर्वाणि सूत्राणि विवरणं कृत्वा प्रक्रियां दर्शयितुम् अहं सद्यस्थितौ न शक्नोमि। केवलं सूत्राणि केवलं वदामि। सुप्रत्ययस्य लोपः भवति। सुप्रत्ययस्य लोपः भवति हल्ङ्याभ्यो दीर्घात् सुतिस्य अपृक्तं हल् इति सूत्रेण। तर्हि मित्रद्रु इति हकारस्य स्थाने तत्र होठः इति एकं सूत्रमस्ति। होठः इति सूत्रमस्ति। होठः इति सूत्रेण ढत्वं तं बाधित्वा तत्र एकं सूत्रम् इतोपि अस्ति। वा द्रुह मुह श्नुह श्निहाम् इति तत्र विकल्पेन घकारादेशः भवति। विकल्पेन घकारादेशः भवति। एवं भवति। सूत्रमस्ति वा द्रुह मुह श्नुह श्निहाम् इति सूत्रमस्ति। किञ्चित् कानिचन सूत्राणि तद् प्रकरणं पूर्वं पठितवन्तः चेत् सरलं भवति, अन्यथा किञ्चित् कष्टं भवति। एतद् वा एतत् सूत्रमस्ति। वा द्रुह मुह श्नुह श्निहाम् इति सूत्रमस्ति। द्रुह मुह श्नुह श्निह एतेषां धातूनां हकारस्य पदान्ते झलि परे वा विकल्पेन खकारादेशः भवति इति अस्ति। तत्र तेन कारणेन तत्र पश्यतु। मित्र तत्र किं भवति? तत्र द्रुघ इति भवति। तस्य पुनः तत्र इदानीं मित्रद्रु किं जातं? घ अभवत्। घकारादेशः भवति। घकारात् तत्र मित्र इदानीं किं जातं? मित्र एकक्षणं मित्र एवम् अभवत्। रैट्। इदानीम् इतः परं किं भवति इति पश्यामः। नेक्स्ट् स्टेप् मध्ये मित्र इति भवति। तदनन्तरम् इतोपि एकं सूत्रमस्ति, एक भष् भाव विधायकं सूत्रमस्ति।
इदानीम् एतद् बहु सीरियस्लि भवन्तः मा पश्यन्तु, केवलं अहं केवलं वदामि तावदेव, कारणं दीर्घसूत्राणि सन्ति। एकाचो भशो एतदेकं सूत्रमस्ति अनन्तपुल्लिङ्गप्रकरणे। एकाचो भशो भष् झषन्तस्य स्फोः इति एकं सूत्रमस्ति। ध्व सकारे ध्व इति परे धातोः यः एकाच् झषन्तः अवयवः तस्य भष् वर्णस्य तत्र किं भवति, पदान्ते सकारे अथवा ध्व शब्दे वा परे भष् भवति इति उक्तम्। भष् भावः विधीयते। भष् भावः, भष् इत्युक्ते जभन्य जभन्य गडधष् इति अस्ति। अत्र प्रत्यक्षरूपेण किं भवति इत्युक्ते एतस्य दकारस्य स्थाने धकारादेशः भवति, भष् भावः भवति, धकारादेशः भवति। धकारादेशः भवति चेत् किं भवति, एवं ध इति भवति। अनन्तरं रु इति तु अस्ति एव, अनन्तरं घ। एवं भवति। पश्यतु, मित्रधृक् इति भवति, मित्रधृक् इति भवति, अर्थात् दकारस्य स्थाने धकारादेशः आगतः, मित्रधृक् इति भवति। तत्र किं भवति, पुनः घकारस्य स्थाने तत्र झलां जशोन्ते इति सूत्रेण एतस्य मित्र ग इति भवति। झलां जशोन्ते इति सूत्रेण जश् भावः, जश् भावे सति मित्रधृक् मित्रधृग् इति गकारः भवति। गकार उत्तरं पुनः तत्र वावसाने इति सूत्रेण चर्त्वे मित्रधृक् इति रूपं भवति, मित्रधृक् इति रूपं भवति। इति प्रक्रिया। वस्तुतः अलङ्काररूपाणां केषाञ्चन प्रथमा एकवचने एतादृश कठिनता अस्ति, अर्थात् बहूनां तत्र बहुविधसूत्राणां तत्र प्रवृत्तिः भवति। अनन्तरं द्वितीयातः आरभ्य किमपि नास्ति। यदा मित्रद्रुह द्वितीयातः सरलमस्ति, प्रथम एकवचनरूपेषु अपि एव अधिकभेदः। यदा वयं गच्छामः, पश्यतु, मित्र अनन्तरं किमस्ति, धातुः अस्ति, अहं तदपि दर्शयामि भवते, अन्यथा भवन्तः चिन्तयन्ति यत् सर्वम् एवमेव अस्ति इति। तथा नास्ति, केवलं प्रथम एकवचने। इदानीं पश्यतु, अत्र एवमस्ति। यदा द्विवचनं पश्यतु, द्विवचनं पश्यतु, मित्रद्रुह औ, मित्रद्रुहौ किमपि नास्ति तत्र, मित्रद्रुह औ। तर्हि मित्रधृक् अथवा मित्रदृग इति सिद्धरूपद्वयं, तत्र वैकल्पिकरूपद्वयं, मित्रधृक् मित्रदृग इति, अनन्तरं मित्रद्रुहौ मित्रद्रुहः इति सिद्धरूपं। यदा मित्रद्रुहः जस् भवति, तत्रापि किमपि नास्ति। यदा एकवचने द्विवचने च समानं, द्विवचने बहुवचने च अधिक एवं नास्ति। मित्रद्रुह इति अभवत्। पश्यतु, जस् प्रत्ययः बहुवचने, जस् प्रत्ययः भवति चेत् अस् भवति, अस् भवति चेत् मित्रद्रुह अस् मित्रद्रुहस्, सकारस्य द्वितीये विसर्गे मित्रद्रुहः इति बहुवचनरूपं। तर्हि एवं रूपमस्ति, मित्रधृक् मित्रद्रुहौ मित्रद्रुहः इति तत्र सिद्धरूपं भवति। तत्र एवमस्ति, प्रकर्षेण द्रुह्यति इति किं भवति, प्रधृक् समानरूपम्। इदानीं प्रक्रियां न दर्शयामि, समानमेव, धृक् इति एव तत्र प्रा उपसर्गः योजनीयः। प्रकर्षेण द्रुह्यति, प्रकर्षेण द्रुह्यति इति प्रधृक्। तदनन्तरम् अग्रिमं तत्र सिद्धरूपं प्रधृक्, प्रधृक् इति भवति। वस्तुतः इतोपि रूपाणि भवन्ति प्रथम एकवचने, अहं न दर्शितवान्, कारणं तत्र भष्भावः अपि वैकल्पिकः तेन कारणेन। परन्तु अनन्तरं तत् त्यजतु। इदानीम्
इदानीं तावदहं न गच्छामि, केवलं प्राथमिकरूपं दर्शयामि। गोधुक् इति अस्ति, गोधुक् इति तत्र धातुः अस्ति दुह धातु। इदानीं कियत्पर्यन्तम् आगतम् अस्माकम्? एकक्षणम्। पश्यतु, सत् अभवत्, सु अभवत्, द्विष अभवत्, द्रुह अभवत्। इदानीं दुह धातु तत्र अस्ति गोधुक् इति शब्दः। गोधुक्, गोधुक् इत्युक्ते कः अर्थः? यः तत्र गां दोग्धि, यदा यः दोहनकार्यं करोति सः गोधुक्, गोधुक् इति अस्ति। गोधुक् इति अस्ति। दुह प्रपूरणे इति धातु, दुह प्रपूरणे इति धातुः अस्ति। इतः पूर्वं वयं दृष्टवन्तः। दुह प्रपूरणे, दोग्धि, दुग्धः, दुहन्ति इति परस्मैपदी, दुग्धे दुहाते इत्यादि तत्र परस्मै आत्मनेपदी, एवम् उभयपदी रूपमस्ति। तत्र तर्हि गां दोग्धि, गां दोग्धि इति, गां दोग्धि इति लौकिकविग्रहः। गो अम् इति, अनन्तरं धातु अस्ति दुह धातु, दुह धातोः किप्पु प्रत्ययः, किप्पु प्रत्ययः। एवम् अलौकिकविग्रहः, एवम् अलौकिकविग्रहः। एवं स्थिते सति दुह तत्र भवति, प्रातिपदिकम् अभवत्। इदानीम् अन्य सर्वं लुप्यते, गो इति भवति, गो इति भवति, अनन्तरं दुह इति भवति। एवं भवति, गोदुह इति भवति। किप् सर्वलोपी अस्ति, अम् इत्यस्य ङस् भवति, तस्य पुनः समासः भवति, लोपः भवति, गोदुह इति भवति। सुप्रत्ययः भवति, सुप्रत्ययस्य लोपः भवति। हल्ङ्याभ्यो दीर्घात् सुतिस्य अपृक्तं हल इति सूत्रेण सुप्रत्ययस्य लोपः भवति। तर्हि पुनः अवशिष्यते गोदुह इति अवशिष्यते। एवम् अस्ति गोदुह। तत्र पुनः अन्ये एतत् सर्वं भवति। तत्रापि एवम् अस्ति, तत्रापि होठः इति सूत्रेण ढ भवितुमर्हति, तं बाधित्वा तत्र दादेर्धातोर्घः इति एकं सूत्रमस्ति। दादेर्धातोर्घः इति सूत्रम्। एकवारं दर्शयामि सूत्रं। दादेर्धातोर्घः इति सूत्रं दर्शयितुं मम प्रयासः। दादेर्धातोर्घः इति सूत्रं पश्यतु। दादेः धातोः घः इति अस्ति। द आदौ यः धातोः भवति, दकारादि धातोः अन्तिमहकारस्य पदान्ते झल् वर्णे वा परे किं भवति, खकारादेशः भवति इति नियमः। तर्हि गोधुक् इत्यस्य कथं प्रक्रिया भवति इति पश्यामः। तत्र किं भवति, इदानीं तत्र गोदुह इत्यस्य स्थाने तत्र किं भवति, हकारस्य स्थाने कः आदेशः भवति? घकारः आदेशः भवति, रैट्? खकारादेशः भवति। तदनन्तरं किं भवति, खकारादेशः जातः। तर्हि गोदु इति पर्यन्तं तिष्ठति। गोदु इति स्थितिः। तत्र पुनः एवमस्ति, गोदु इति एकाचो बशो भष् झषन्तस्य स्फोः इति तत्सूत्रं। तेन सूत्रेण भष् भावः भवति। भष् भावः भवति चेत् तत्र दकारस्य स्थाने किं भवति, धकारादेशः। अनन्तरं
एतदपि भवति। तर्हि इदानीं किं जातम्? एतत् पूर्वं दृष्टं तदेव गोधुग् गोधुग् इति भवति। इदानीं घकारस्य स्थाने जलां जशोन्ति इति सूत्रेण तत्र गकारः भवति। गो धु ग इति भवति। वावसाने इति सूत्रेण चर्त्वं भवति। गो धु क इति भवति। गोधुक् इति रूपं भवति। गोधुक् इति प्रथमा एकवचनं। गोधुक् गोदुहौ गोदुहः इति सिद्धरूपं। गोधुक् तत्रापि रूपद्वयमस्ति, ऑब्लिक् अस्ति वस्तुतः। अत्र एतत् प्रथमा एकवचने रूपद्वयं भवति। प्रथमा एकवचने गोधुक् इत्यपि भवति, गोधु ग इत्यपि भवति, रूपद्वयं भवति। व्यावसाने इति चर्तुं वैकल्पिकमस्ति। तेन कारणेन गोधुक् इत्यपि रूपमस्ति, गोधुग इत्यपि रूपमस्ति। तर्हि एवं प्रकर्षेण दोग्धी इति प्रधुक् इति अस्ति। प्रकर्षेण दोग्धी इति प्रधुक्, उत्तमरीत्या दोहनं करोति यः सः। अग्रिमधातुः अस्ति अस्माकं किमस्ति? युज धातुः अस्ति। युज धातोः उदाहरणमस्ति अश्वयुक् इति उदाहरणम्। अश्वयुक् इत्युक्ते तत्र युजिर्योगे इति धातु। युजिर्योगे तत्र अश्वं युनक्ति इति तत्र अस्ति। धातुः अस्ति युजिर्योगे इति धातु। युजिर्योगे इति धातु युज इति अवशिष्येत। मूलधातु युजिर्योगे। न वियुक्ते नियमेन मूढः भगवद्गीता प्रकृतिस्त्वां नियोक्ष्यति इति। एवं उदाहरणानि भवन्ति, तत्र प्रयोगाः भवन्ति। अर्थात् युनक्ति इत्यपि अस्ति, युङ्क्ते इत्यपि अस्ति, उभयपदी अस्ति। युङ्क्ते युञ्जाते युञ्जते इति सिद्धरूपं भवति। युङ्क्ति युञ्जाते युञ्जते इति सिद्धरूपं भवति। तर्हि अश्वं किं करोति? युनक्ति। अश्वं युनक्ति इति अस्ति। अश्वं युनक्ति। तर्हि किं भवति? अश्व इति शब्दः भवति। तत्र अश्वं युज धातु किप् प्रत्ययः भवति। एवम् अलौकिकविग्रहः अश्वं युनक्ति इति अस्ति। अश्वयुक् यः अश्वस्य बन्धनं करोति, अर्थात् रथादिषु अश्वस्य बन्धनं यः करोति सेवकः भवति। यदा राज्ञः रथः भवति तस्मिन् रथे यः अश्वान् युङ्क्ते सः अश्वं युनक्ति, सः अश्वयुक् इति उच्यते। तत्र क्युप् प्रत्ययः अनेन सूत्रेण क्युप् प्रत्ययस्य लोपः भवति। अनन्तरम् एतस्य समास इत्यादिकं यथा पूर्वं भवति। तर्हि अश्वयुज इति प्रातिपदिकं भवति। अश्वयुज इति प्रातिपदिकं भवति। अश्वयुज इति प्रातिपदिकं भवति। तस्मात् सुप्रत्ययः भवति। सुप्रत्ययस्य अश्व युज इति भवति। सुप्रत्ययस्य लोपः जातः। युज इत्यस्य स्थाने तत्र किं भवति? तत्र चोः कुः इति एकं सूत्रं। चोः कुः इति सूत्रेण चवर्गस्य स्थाने कवर्गादेशः भवति। कवर्गादेशः भवति चेत् तत्र ज इत्यस्य स्थाने किं भवति? कवर्गादेशः भवति, गकारः भवति। तर्हि अश्वयुग इति भवति सूत्रं। चोः कुः इति सूत्रम्। अश्वयुग इति भवति। अश्वयुग इति भूत्वा तत्र वावसाने इति सूत्रेण
चर्त्वे अश्व युक् इति प्रथमं रूपं तत्र भवति। अश्व युक् इति अश्वयुग इति वैकल्पिकं रूपम्। अश्वयुक् अथवा अश्वयुग इति रूपद्वयं भवति। अश्वयुक्, अश्वयुजौ, अश्वयुजः इति सिद्धरूपम्। अश्वयुक्, अश्वयुजौ, अश्वयुजः इति तस्य सिद्धरूपं भवति। तत्र एतावत् अभवत्। इदानीम् अश्वयुक् इति तत्र उपसर्गविषयः अस्ति। प्रयुक् इति प्रकर्षेण युनक्ति इति प्रयुक्। प्रकर्षेण युनक्ति इति प्रयुक् इति रूपं भवति। एतावदेव अद्य भवतु। एतस्य अवशिष्टरूपाणि वयं श्वः पश्यामः। शान्तिमन्त्रेण कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः।